द्विभिः मतान्तरम् अनुद्य जैमिनिवदे देवतानाम् अधिकारः नास्ति इति साधयित्वा इदानीम् एते इत्येव अभ्युपेतव्या इति भावः मनुष्याणां ब्रह्मविद्याधिकारतया। तो तत्र ये सूत्रमत्र एकं मन्त्रमत्र प्रवाणीक्रियते तद्यो यो देवानां प्रत्यबुध्यत स एव तदभवत् तदा ऋषीणां तथा मनुष्याणाम् इति ब्रह्मविद्याधिकारितया परिसङ्ख्यानस्य अशक्यत्वात्। तत्र परिसङ्ख्यानं केवलं देवतानां तद् यो देवानां प्रत्यबुध्यत तत्र अस्य परिसङ्ख्यानं यत् केवलं ऋषिभ्यः वो मनुष्येभ्यः य एव प्रत्यबुध्यत स तत्तदव अभवत् इति परिसङ्ख्यानम् अत्र न संख्यते न समीचीनं समीचीनं न वर्तते। भावं तु बादरायणो अस्ति कल्पान्तर इति अयमाशयः वसुवादित्यम् आदित्यादिकम् एव अत्र प्राप्यं फलम्। वसूनाम् एव एको भूत्वा इत्यादि स्वारस्यात् विष्णुभावप्राप्तिः अत्यन्तम् असम्भाविता इति बाधकात् तत्साम्यं फलमश्नीयते न चात्रापि वसुवादिसङ्ख्यातिरेकप्रसङ्गो बाधको अस्ति इति वाच्यम्। वर्तमानस्वार्थ्याधिकारसमाप्त्यर्थं कल्पान्तरे भाविवस्वादिसृष्टिमयी तदन्यतमभावप्राप्तेः फलत्वसम्भवात्। वसवा सन्नैव वसुत्वं प्राप्त्यर्थं किमर्थं विद्यादीनि उपासितुं शक्यन्ते। तत्र प्रोक्तं पूर्वमेव सन् भावी युनौ अर्थात् भावी युनौ एतेषां पशुत्व एतेषां वसुत्व युनौ अपि एतेषां वसुत्वं स्यात् इति कृत्वा वसुत्वेपि एतेषां पुनः वसुत्वं साध्यते। वसुवादिसंख्या श्रुतिबलेन तत्तदुपासनकर्मणां विपाकक्रमकल्पनोपपत्तेः प्रलयश्रुतिबलेन भिन्नकालजातानामपि सर्वप्राणिगदेहादि वियोजककर्मणां विपाकयौगपत्यकल्पनवत्। शिवम मणि पठ्यते भवता? प्रणम्यन्ते स्वामी स्वामित्रः किञ्चित् बहिरस्मि स्वामी। अच्छा, अन्यथा पूर्वपक्षिणोऽपि प्रस्तुतो यद् वसुत्वादिप्रापकं कर्माभिमतं तदनुष्ठितवताम् अष्टाधिकानां युगवद् उपस्थितौ संख्यातिरेकस्य अनिवार्यत्वात्। अष्टौ वसवः तत्र एकः कश्चित् येषां मधु ब्राह्मणादि उपासनया अपरः अपि कश्चित् अपरः वसुः सञ्जातः तेन वसूनां संख्या नवसंख्या इति प्रसज्येत। एवं च फलपर्यालोचनाय अवस्वादीनामेव उपास्यत्वम् अभ्युगन्तव्यम् इत्यस्य संघे सति उपसंहारस्वारः स्यात् वस्वादि अंतर्यामी परमेश्वर उपास्य इति उक्तम्। वस्वादीनां पर्यालोचनाय अवस्वादीनामेव उपास्यत्वम् अभ्युपगन्तव्यम्। पूर्वमेव वसुभावं प्राप्ता उपसमाः सन् वसूनां पुनः उपासनां कथं कुर्युः? तत्र पूर्वमेव तत्र वसु व्यतिरिक्तानाम् अवसूनाम् उपासना अत्र सुसङ्गतं न तु वसुभ्य एव वसुभावं वसुभावं प्रतिविवित्सया वसुभावप्राप्त्यर्थम् अग्रिमे कल्पे वसुत्वादिप्रापकं कर्माभिमतं तदनुष्ठितम् अष्टाधिकानां युगपदुपस्थितौ तत्र उभयोः एकाधिकस्यापि तत्र भविष्यति। एकः तत्र वैषम्यम् एकः भवति यत् वसूनाम् अधिकानां वसूनां संख्यायां वैषम्यं जायते और अन्यथा पूर्वपक्षिणोऽपि वस्तुतो यद्वसुत्वादिप्रापकं कर्माभिमतं
तदनुष्ठितवताम् अष्टाधिकानां युगपदुपस्थितौ संख्यातिरेकस्य अनिवार्यत्वात्। तो अत एव उपसंहारस्य पर्यालोचनाय वसुवादीनाम् एव उपास्यत्वम् अभ्युपगन्तव्यम् इत्यस्य संगे सति उपसंहारस्य स्वारस्यात् वसुवादि अंतर्यामि परमेश्वरस्य उपास्य परमेश्वरः उपास्य इति युक्तम्। तत्र वसुवादिरूपेण वर्तमानम् अंतर्यामी परमेश्वरः एव अत्र उपास्यः। तत्र अनेन उपक्रमोपसंहारयोः अनयोः वैषम्यम् अपि नायाति। उपक्रमोपसंहारयोः ऐक्यम् अपि अनेनैव सिद्ध्यति। अतो न पूर्वोक्त दोष प्रसक्ति उपसंहार स्वारस्य सिद्धम अर्थम उपसंहार स्वारस्यं च विविच्य दर्शयितुम् उपक्रमते कार्यकारण इत्यादिना कार्यावस्थ ब्रह्मोपासनोपदेशं दर्शयति। कार्यावस्थ ब्रह्मोपासनोपदेशं दर्शयति। तत्रेति आदित्य वसुवादीनां नामानि। आदित्यस्य वसुवादिदेव भोग्य मधुत्वेन रूपितं ज्योतिर्मण्डलं रूपं वसुवादीनां तत्तदमृत भोग आक्षिप्तानि रूपाणि आदित्यस्य पुरस्तादुदेता पश्चादस्तमेता इत्यादिना निर्दिष्टं कृत्य वसुवादीनां तद्वसव उपजीवन्ति इत्यादिना निर्दिष्टं कृतम्। आदित्यानां पुरस्तादुदेता पश्चात् अस्तमिता पश्चिमायां दिशि अस्तं गच्छति इत्यादि कृत्यं निर्दिष्टम्। एवं वसुवादीनामपि तद् वसव उपजीवन्ति इत्यादि निर्दिष्टं कृतम्। एवं भूतानाम् आदियुक्ततया कार्यभूतेषु आदित्यादि जीवेषु अन्तर्यामितया अवस्थितं ब्रह्म तदवस्थम् उच्यते। अत्र तादवस्थ्यरीत्या ब्रह्मणः किं भवति उपदेशः कार्यावस्थब्रह्मोपासनोपदेशम्। तदवस्थम् उच्यते कारणावस्थब्रह्मोपासनोपदेशं दर्शयति। अथ तत इति ब्रह्मदिवसरूपस्य कल्पस्य ब्रह्मदिवसरूपकल्पः ब्रह्मणा एके अनि एकस्मिन् अनि एकः दिवा भवति। तत्समाप्त्यनन्तरं समुदयात् अनन्तरम् उदयास्तमयाभ्यां प्राणी अनुग्रहादूर्ध्वम् उदयास्तमय कृत्यरहित इत्यर्थः। तो उदयास्तमयो प्राणिनाम् उदयास्तमयो प्राणिनां किं भवति संग्रहाय भवति अनुग्रहाय भवति। अनुगृहीतेषु प्राणिषु ततः परं सकृद्दिवा भवति। तदनन्तरं तस्य प्राणी अनुग्रहात् ऊर्ध्वम् उदयास्तमय कृत्यरहितं। तदनन्तरं तस्य नोदेति नास्तमायाति संविदेशा स्वयं प्रभा इति रीत्या सूर्यस्य आदित्यादीनां तत्र पुरस्तादुदेता पश्चादस्तमेता इत्यादि कृत्यं नावशिष्यते। कृत्याभावादेव तदु उपयोगिराहित्यं तत्प्रवृत्तिनिमित्तानां राहित्यं च खलु। न हवा अस्मै कार्यकारणावस्थ ब्रह्मविदे नामरूपकृत्ययुक्तदशायाम् अपि आदित्यो नोदेति तत्प्रयुक्तप्रकाशा अनपेक्षणात्। तो तस्य सकृद्दिवा भवति। यत्र सकृद्हि वा तत्र कश्चित् सकामुद्रण त्रुटिः वर्तते। सकृद्दिवा भवति। एकवारम् एव पुनः तस्य लोपः न विद्यते। न दृशेर्विपरिलोपो विद्यते अविनाशित्वात्। एवमेव तस्य सकृद्दिवा। किन्तु अस्मै ब्रह्मविदे सकृद्दिव इव भवति सदैवाहर्भवति सन्ततमनावृत्त सर्वविषयज्ञानप्रकाशोऽस्य भवति इत्यर्थः। अस्मा इत्युक्तं कस्मा इत्याकाङ्क्षायाम् उच्यते। अस्मात् कारणात् य एताम् ब्रह्मोपनिषदं ब्रह्मविद्यां वेद ब्रह्मोपासनां करोति इत्यर्थः। अथवा उपनिषद शब्दो अत्र ब्रह्मगत उपासना विषय
प्राग उपदिष्ट रहस्य धर्म बाजी। ब्रह्मगत उपासना विषय ब्रह्मण अत्र उपास्य ब्रह्मण उपनिषत् शब्देन ब्रह्मगत उपासना विषय प्रागुपदिष्ट रहस्य धर्मवाची। उपासना विषयात् पूर्वं यत् रहस्य धर्मं वर्तते ब्रह्मणः तस्यैव नाम उपनिषत्। एवं उपसंहारे ब्रह्म प्राप्ति फल श्रवणात् ब्रह्म विद्यात्व श्रवणात् च वस्वादि शब्दा वस्वादि अंतर्यामी परा इति तदुपासनायां वस्वादीनाम् अधिकारः संभवति इति अवान्तर चिंतोपसंहार पूर्वकम् अधिकरणार्थम् उपसंहरति। तो एवं उपसंहारे भी उपक्रमे भी यह ब्रह्म प्राप्ति फल श्रवम ब्रह्म विद्यात्व श्रवणात् वसुआदि शब्देभ्यः वसुआदि अंतर्यामी पर तत्र वसु इति पदेन अष्टौ वसवः एव अर्थः न गृह्यते, किन्तु वसु वस्वादिरूपेण रूपेण वर्तमानम् अंतर्यामी एव अत्र स्वीक्रियते। तो एवं सति अंतर्यामिणः वस्वादिरूपेण स्थितस्य अंतर्यामिणः उपासनायां वस्वादीनाम् अधिकारः संभवति इति न काचित् विप्रतिपत्तिः। अवान्तरचिन्तोपसंहार पूर्वकम् अधिकरणार्थम् उपसंहरति। तत इति मध्वादिषु इत्यादि शब्देन संवर्ग विद्यादि संग्रह। मधु इति मधु विद्या अयं वाव अयम् आदित्यः देवानां मधुः। तो मधु ब्राह्मणे अन्यत्रापि संवर्ग विद्या वर्तते। संवर्ग विद्या ये रैग्वः सुयुग्वा रैग्वेन कस्मैचित् राज्ञे अजातशत्रवे संवर्ग विद्या उपदिष्टा। तो संवर्ग विद्या प्रभृतीनाम् अन्यासामपि विद्यानामपि तत्र संग्रहः भवति मध्वादिषु इत्यादि शब्देन। यतो हि मध्वादिषु अपि देवानाम् अधिकारः अत एव अर्थात् अनया एव रीत्या संवर्गादि विद्यासु अपि देवतानाम् अधिकारः साधितुं शक्यते। अत्र इत्थम् आशंकान्तरं समुन्मिषति मधुविद्यां वसुवादीनाम् अधिकार संभवेपि ये वसुवादि पदात् उत्कृष्टे पदे स्थिता इन्द्रादयः तेषां तस्याम् अधिकारो न स्यात्। तो बहुधनाम वसुवादीनाम् अधिकारः, किन्तु ये वसुवादीन् अपेक्ष्य तत्र बहुविधा देवता भवन्ति। आजान देवता, कर्म देवता और इंद्रादीनां प्रजापति प्रभृतयः सर्वेषां ये वसुवादीनां यदि अधिकारः न भवति इति भवता नाम जैमिनिः एवं मनुते यत् वसूनाम् अधिकारः नास्ति, तर्हि महाभूतवसूनाम् अधिकारः इन्द्रादीनामपि अत्र अधिकारः वर्तते न वा। वसुवादिपदात् उत्कृष्टे पदे स्थिता इन्द्रादयः तेषां तस्याम् अधिकारो न स्यात्। मधुविद्यादीनां वसूनाम् आदित्यानां वसूनाम् अधिकारः वरं स्यात्, किन्तु वसुवादिभ्योऽपि उत्कृष्टतराणाम् इन्द्रादीनाम् अधिकारः न स्यात्। उत्कृष्टपदे स्थितानाम् अपकृष्टपदप्राप्तिपूर्वकं मुक्त्यर्थित्वा संभवात्। यदि अपकृष्टानाम् अपकृष्टपदे स्थितैः यत् प्राप्यते उत्कृष्टपदे स्थितैः तन्न प्राप्यते, तो इंद्रादि उत्कृष्ट पद प्राप्ति पूर्वकं मुक्तिफलार अत्र मुक्ति अपि अस्य एवं विदः सकृद्दिवा भवति इत्यादिभिः मोक्षः अपि अस्य फलं प्रोक्तम्। अस्य उपासनाया मुक्तिफलानाम् अप्रतीक परमेश्वरोपासनानां च सत्त्वात्। मुक्तिफलानां ब्रह्म विष्णुआदि प्रतीक परमेश्वर उपासनानां ब्रह्म विष्णुआदि प्रतीक तत्व प्रतीकोपासनायां किंचित प्राप्ति व्यवधान रहित मुक्तिफलानां तत्र ब्रह्म विष्णु इत्यादि नाम प्रतीकोपासनया किंचित प्राप्ति व्यवधान रहितं किंचित तत्र सावशेषः प्राप्तिर्भवति, प्राप्तौ व्यवधानं न भवति, तादृशी मुक्तिः किंचित प्राप्ति व्यवधान रहित मुक्तिफलानां
अप्रतीक परमेश्वर उपासनानां च सत्त्वात् ब्रह्म विष्णुआदि प्रतीक परमेश्वर उपासनानां किंचित किंचित प्राप्ति व्यवधानं न भवति और जो किंचित प्राप्त व्यवधान रहिता मुक्ति भवति और अप्रतीक अप्रतीक उपासनानां च तत्र अप्रतीक उपासनानां किंचित प्राप्ति व्यवधानम् अर्थात किंचिदपि प्राप्ति व्यवधानं न भवति तत्र इदं मुक्तिः इदम् अत्र इदम् उत्तरं वैवतं नैरण्यगरभान्त सकलो भोगविरक्तस्य ब्रह्मानन्दैकप्रेप्सोः मोक्ष्यमाणस्य उत्कृष्टपदप्राप्तिपूर्वकमुक्तिफलासु अपि विद्यासु नोत्कृष्टपदार्थित्वेन प्रवृत्तिरुपपादयितुं शक्या इति आनुषङ्गिकया भवत्सु फलान्तरेषु अर्थिनामेव मुक्तिमात्रार्थिना प्रवृत्तिरुपपादनीया अत्र द्विधा स्थितिः जायते ये हिरण्यगर्भपर्यन्त सकल भोगेषु काकविष्टावत् तुच्छबुद्धिं निदधानाः सन्ति तेषां प्रवृत्तिः उपपादयितुं तेषाम् अत्र उपासनायां प्रवृत्तिः उपपादयितुं शक्या प्रवृत्तिः उपपादयितुं न शक्या उत्कृष्टपदार्थित्व सर्वोत्कृष्टे पदार्थे यदा कश्चित् चक्रवर्ती सम्राट् सार्वभौमः संपूर्णं जगतीं विजित्य किं ग्रामाटवीं विजित्य किं मोदेत तो एक ग्राममात्रं विजित्य तस्य कश्चित् हर्षविशेषः न भवति तत्र प्रवृत्तिरपि न भवति एवमेव यः ऐहिकामुष्मिकेभ्यः निर्विण्णः यः एकान्ततः स्वात्मा भेदेन ब्रह्माभ्युपगमम् इच्छति तस्य कृते क्वचित् विद्यासु उत्कृष्टपदार्थित्वेन प्रवृत्तिः उपपादयितुं न शक्यते स्वात्मावबोधात् अधिकं न किञ्चित् किमासीत् यो वर्तते किं नाम निर्गता इतोऽपि किञ्चित् परतोऽपि किञ्चित् यतो यतो यामि ततो न किञ्चित् विचार्य पश्यामि जगत न किञ्चित् स्वात्मावबोधात् अधिकं न किञ्चित् ये स्वात्मावबोधात् यः अधिकं किमपि अधिकं न जानानः उत्कृष्टपदप्राप्तिपूर्वकं मुक्तफलविद्यासु उत्कृष्टपदार्थेन न उत्कृष्टपदार्थित्वेन प्रवृत्तिरुपपादयितुं शक्य इति आनुषङ्गिकतया भवत्सु फलान्तरेषु अनर्थिनामेव मुक्तिमात्रार्थितया प्रवृत्तिरुपपादनीया तो मुक्ति व्यतिरेक्तेषु ये फलान्तरेषु अनर्थिनामेव ये फलान्तरेषु निर्विण्णाः तत्र ये फलान्तराणि न इच्छन्ति येभ्यः निर्विण्णाः ये मोक्षैक मुक्तिमात्रार्थितया येषां प्रवृत्तिः तेषाम् इन्द्रादीनाम् अपि मधुविद्या तेषु उपपादयितुं शक्या इति चेत् तत्र इन्द्रादीनामपि मधुविद्यादिषु प्रवृत्तिः उपपादयितुं शक्या इति चेत् मैवं तस्याम् अग्निविद्यावत् तदङ्गानि तासाम् अवान्तरफलमुक्तमगिरोकप्राप्तिः तत्र अग्निभिः परिपाल्यत्वं च तस्याम् अपि तस्यां नाम यत्र उपकोसलादिविद्यानाम् उपकोसलविद्यायामपि देवानाम् अधिकारः उपपादनीयः उपकोसलविद्यायामपि देवानाम् अधिकारे उपकोसलः एवन्ये प्रश्नोपनिषद् वर्तते मुण्डकोपनिषत् तस्यामपि हि एवं शङ्का स्यात् तस्याम् अग्निविद्याः तद्वदङ्गानि तासाम् अवान्तरफलं मुक्तम् अग्निलोकप्राप्तिः तत्र अग्निभिः परिपाल्यत्वं च अग्निलोके अग्निभिः परिपाल्यते सर्वमिदम् अंतर उपपत्ते इत्यधिकरणे एव दर्शितं तथा भूताय अंतरफलार्थित्वम् अग्नेः तदुत्कृष्टदेवानां च न संभवति इति अनङ्गानुष्ठानरहितानां देवतानां प्रधानेन अधिकार इत्युक्तरीत्या एव तस्यामपि अधिकार सिद्ध्यति क्व ये अत्र अग्निविद्यायाम् उपकोसलविद्यायाम् अपि देवतानाम् अधिकारः सिद्ध्यति ननु एवमपि देवतानां ब्रह्मविद्याधिकारो न सम्भवति उपकोसलविद्यायाम् अग्निविद्यायां देवतानाम् अधिकारः
भवति इत्यनेनैव अत्र ब्रह्मविद्यायाम् अधिकारः तु न सम्भवति। तदङ्गभूत अर्चिरादि गत्यनुस्मरण असम्भवात्। ब्रह्मविद्यायाः अङ्गभूत अर्चिरादिगति अर्चिरादि गत्या दक्षिणमार्गेण सुषुम्नानाड्या ब्रह्मलोकपर्यन्तं गति यद्वा उपासनया देवलोकप्रतिपत्तिकरः इति वचनात् तत्र अर्चिरादि गति अनुस्मरणा संभवात्। तत्र अर्चिरादि गति ये अग्नि उपासकस्य और कस्य उपकोशल विद्यायां अग्नेः उपासनया अग्नेः उपासनया अर्चिरादिगतिः अर्चिरादिगतिः न संभवति इति। तदेवो अग्रज्वलनं तत्प्रकाशित द्वारो विद्यासामर्थ्या तत्शेष गत्यनुस्मृतिरयोगात् च हार्दानुगृहीत शताधिकया इति अस्मिन् सूत्रे तदोकोग्रज्वलनं सूत्रे हि सूत्रकारै एव गत्यनुस्मरणस्य विद्याङ्गत्वम् वक्ष्यति। तत्र अर्चिरादिगति स्मरणं विद्याङ्गत्वं विव वर्तते। योगिनः प्रति स्मर्यते स्मार्ते च इति सूत्रे अग्निज्योतिरः शुक्ल षण्मासा उत्तरायणं प्रयाता तत्र गच्छन्ति ब्रह्मविदु जनाः इति श्लोकात् इति वचनात् इति श्लोकस्य योगिनां विद्याङ्गतया अनुदिनस्मर्तव्यायाम् अर्चिरादिगतौ तात्पर्यं वक्ष्यते। ये अनुदिनस्मर्तव्यायाम् आप्रायणात् उपासना इति वचनात् अनुदिनं यावतायुः अस्य स्मरणं कृते सति एव योगिनाम् एवं भवति। तस्मिन् गतिः अर्चिरादिगतिर्भवति। आतिवाहिकदेवतागणयुक्त गत्यनुस्मरणात् स्मरणम् अग्न्यादित उपरि स्थितानामादित्यादीनां सम्भवति। तत्र अग्न्यादि आदिवाहिकदेवता गणयुक्त गति अनुस्मरणम् अग्न्यादितः उपरि स्थितानाम् आदित्यानां तत् न संभवति। अर्चिरादिगतिः तत्र आतिवाहिकदेवता गणयुक्त अग्न्यादिभ्यः उपरि स्थितानाम् आदित्यानां तद् न संभवति। न चाग्न्यादीनाम् आतिवाहिका अन्ये अग्न्यादयः सन्ति। अग्निः स्वयं अग्न्यादि देवतागणानाम् आतिवाहिकत्वे एतेषां पुनः कश्चित् आतिवाहिकः न भवति। आतिवाहिकानां ये सूक्ष्मशरीरम् उत्क्रमणसमये सूक्ष्मशरीरं स्थूलशरीरात् सूक्ष्मशरीरं पृथक्कृत्य यः विरजादिनदीभ्यः परम्पारं नयति यत् शरीरं तस्य शरीरस्य नाम आतिवाहिकं शरीरम्। येभ्यः यः अतिवहति स नाम आतिवाहिकः। यावदधिकारम् अवस्थितिः आधिकारिणाम् इति अधिकरणोक्तन्यायेन कल्पावसाने मुच्यमानेषु तेषु भाविकाले सृक्षमाणानाम् अन्येषाम् अज्ञातीनाम् अभावात्। तो ईदृशाः ये तो येषां कल्पावसाने मोक्षः भवति। ब्रह्मलोकं प्राप्तानाम् अर्चिरादिरूपेण ब्रह्मलोकं प्राप्ताः कल्पावसाने पुनः एतेषां जन्म न भवति। न स भूयोऽभिजायते मानवम् आवर्तं नावर्तते इत्यादि वचनात्। तथा च यथा देवानाम् उद्देश्य देवतान्तराभावेन यागनिवृत्त्यसम्भवात् देवानाम् उद्देश्य यथा कश्चित् यागः आरब्धं देवतान्तराणां तत्र अभावे यतोहि देवतान्तराणि तत्र आदित्यम् उद्दिश्य किमपि आहुत्यादीनं प्रास्यन्ते तत्र अवान्तरः वसुवादीनाम् अभावे तस्य यागनिवृत्तिः न शक्यते। कल्पादौ सृष्टानां ऋषीणां ऋष्यन्तराभावेन आर्षेयवर्णरूपाङ्गान्तरा सम्भवाच्च न यागेषु अधिकारः। कल्पादौ ये ऋषयः सृज्यन्ते वर्णीय ऋष्यन्तराभावे
तो ते कल्प ये सप्तर्षयः ये सर्गादौ ये सृज्यन्ते सृष्टा कल्पादौ सृज्यन्ते तेषां ऋष्यन्तराभावेन तद्व्यतिरिक्त अन्येषां ऋषित्वं न भवति तेषाम् अभावः भवति आर्षेयवर्णरूप अङ्गान्तरा सम्भवः तदनन्तरम् आर्षेयवर्णं तदनन्तरं तद्व्यतिरिक्तानाम् अन्येषां ऋषि आर्षेयवर्णरूप अंगान्तरा संभवात् आर्षेय वर्ण रूप तत्र अन्येषां ऋषीणां तत्र वर्णम् अर्थात् तेषां वर्णं न संभवति न यागेषु अधिकारः अत एव तेषां यागे अधिकारः न भवति केषां ये वर्णीय ऋष्यन्तराभावेन कल्पादौ सृष्टानां ऋषीणाम् अन्तरेण ये ऋषिणामधेयाः भवन्ति तेषां यागेषु अधिकारः न सिद्ध्यति एवं देवतानाम् आतिवाहिक देवतान्तराभावे अग्नि देवतागण आतिवाहिक देवतागण युक्त अग्नि पुनः कश्चित् अग्निः अवरः अग्नि आतिवाहिकः यतो हि न भवति एवमेव देवतानाम् अतिवाहिक देवतान्तराभावेन देवतानाम् अन्यत् कश्चित् आतिवाहिकः न भवति तत्र गति अनुस्मरण रूप अंगा संभवात् विद्यासुनाधिकारः इत्येव युक्तं विद्याशङ्क्याः सर्वथा एतावता पूर्वपक्षः उपस्थापितं देवतानाम् अनधिकारः अनधिकारे युक्तयः दीयन्ते इतः अग्रे अस्य समाधानं सिद्धान्तः अग्रे वक्ष्यति यदि आदिवाहिकगणसहित अर्चिरादिगतिस्मरणदृष्टार्थं तदागन्यादयोऽपि स्वस्वान्तरभावेन अन्येषां मुच्यमानानाम् आतिवाहिकेन गणेन सन्न्यसहितां स्मारयिष्यन्ते आतिवाहिक गणसहित अर्चिरादिगतिस्मरणात् स्मरणम् अदृष्टार्थं तदा अग्न्यादयोऽपि स्वस्वान्तरभावेन अन्येषां मुच्यमानानाम् आतिवाहिकेन गणेन सहितानां स्मारयिष्यन्ते यस्य पंक्ति स्पष्टं नास्ति रामचंद्र महाभाग आचार्य चरणकौलभ्यो अत्रैवं अत्र वादिना तु एतेषाम् अधिकारः अनधिकारः इत्यत्र युक्तया दीयन्ते अग्न्यादिगणानाम् आतिवाहिकानाम् अन्यत्र अग्निः इति कश्चित् देवतान्तरा संभवात् आतिवाहिकत्वं विद्यासु गति अनुस्मरण रूप अंगा संभवात् विद्यासु अधिकारः नास्ति तो यदि अतिवाहिक गण सहित अर्चिरादिगति स्मरणम अदृष्टार्थम अच्छा यदि आतिवाहिक गण सहित अर्चिरादिगति गति स्मरणम अदृष्टार्थम अर्थात अदृष्टम जनयित्वा कश्चित् फलादीनि तस्य फलात् फलं भविष्यति तदागनयोऽपि स्वस्वान्तरभावेन यत्र अदृष्टार्थं नाम ये अपूर्वं वा सत्यम् आचार्यमेव फलजनके कच्चित् अपरपूर्वम् उत्पादयन्ति इत्यर्थः स्वस्वान्तरभावेन अन्येषां मुच्यमानानाम् आतिवाहिकेन गणेन सहितानां स्मरिष्यन्ते तथा अग्नयोऽपि अर्चिरादि गति स्मरणम् अधिष्ठार्थं तदा अग्नयोऽपि स्वस्वान्तरभावेन अन्येषां मुच्यमानानाम् आतिवाहिकेन गणेन सहितानां स्मरिष्यन्ते ये स्वतः अग्न्यादि गणयुक्तानाम् अपि अतिवाहिक गणेन सहितानां ते अन्येषां मुच्यमानानाम् आतिवाहिकेन गणेन सहितानां स्मरिष्यन्ति यदि तु एवं भूतेन मार्गेण निर्तिशयानन्दशाली पदम् अथ अनया विद्यया प्राप्यम् इति स्मरणम् अहरः कर्तव्यायां तत्र अहरः कर्तव्यानाम् आप्रायणात् तत्र स्मरणादीनां कर्तव्यत्वम् उक्तम् उपासनायाः ऋतुभिः उपासनायां ऋतुभिरेव अविशेषस्य भक्षणं तेषां करिष्यमाण कर्मसन्तता विबोध इव कर्मसन्ततौ इव उत्साहजननार्थम्
यत्र स्मरणं विद्ययाः प्राप्यम् इति अस्य स्मरणं निर्तिशयानन्दशाली पदम् अनया अथ अनया विद्यया प्राप्यम् इति स्मरणम् अहरः कर्तव्यायाम् उपासनायाम् ऋत्युगिभिरेव हविशेषस्य भक्षणं यथा ये हविशेषस्य भक्षणं केवलं ऋत्वे एव क्रियते सर्वेभ्यः न ऋत्युगिभिरेव हविशेषस्य भक्षणं तद्वत् ये तत्र इति कर्तव्यताया उपासनायां तद् ये निरतिशयम् उच्यमानानाम् आतिवाहिकगणादिभ्यः निरतिशय आनन्दशाली पदम् अनया विद्यया प्राप्यम् इति यैः प्रत्यहं स्मर्यते तेभ्यः एव तेभ्यः एव अग्न्यादयः करिष्यमाण कर्मसन्ततौ इव उत्साहजननार्थं तत्र उत्साहजननार्थम् अन्येषां ऋत्विग्व्यतिरिक्तानां हविः शेषभक्षण निवारणार्थं वा निवारणार्थं निवारणादिवत् करिष्यमाणकर्मसन्तता इव उत्साहजननार्थं तदाग्न्यादयः स्वस्व अनपेक्षित गत्यंशं विहाय अपेक्षितं स्वस्वपदानुपरि स्थितं गत्यंशं स्मरिष्यन्ति तथा यथा ऋत्विजो अश्वमेधादिषु अनेक पशुप्रभव हविष्येष मध्ये अनपेक्षितांशं विहाय अपेक्षितांशं भक्षयन्ति मृतयजमानके श्रीकर्मणि सूक्तवाक्ये यजमानस्य आयुराशासानादि अभावाद अनपेक्षितम् आयुराशास्त इत्यादिकवंशं विहाय अपेक्षितांशं पठन्ति यत्र यथा विहाय अपेक्षितांशं भक्षयन्ति अनपेक्षितांशं त्यक्त्वा अपेक्षितांशं ऋत्विजाः भक्षयन्ति मृतयजमानके इष्टिकर्मणि यदानीं यजमानाः यज्ञे प्रवृत्ते यजमानः म्रियेत् चेत् तो सूक्तवाक्ये यजमानस्य आयुराशासनादि अभावात् तत्र यजमानस्य आयुराशासनं दीर्घायुत्वं च मे अनमित्रं च मे अनमित्रत्वं च मे मृतस्य यजमानस्य विषये एवं विधः प्रार्थना न शक्यते तो अत एव तत् यजमानस्य तावदंशं तावत् इत्यादिकं वंशं विहाय तावदंशं विहाय अपेक्षितं वंशं पठन्ति तद्वदेव सर्वथा गत्यनुस्मरणस्य अधिष्ठार्थत्वे च देवानामपि तत्सम्भवति इति तेषां विद्याधिकारो युज्यत इति भावः अपरा युक्तिः अनेन दत्तम् अग्न्यादयः स्वस्व अनपेक्षितगत्यंशं विहाय अपेक्षितं स्वस्वपदानाम् उपरि स्थितं गत्यंशं स्मारयिष्यन्ति तदैव गतिस् अनुस्मरणस्य अधिष्ठार्थत्वे सर्वथा गतेः अनुस्मरणस्य अधिष्ठार्थत्वे च देवानामपि तत्सम्भवति तेन अधिष्ठार्थत्वमपि देवानपि सम्भवति तेषां विद्याधिकारो युज्यत इति भावः शिवं मणि गृहं प्राप्तः न वा ननु देवानां ब्रह्मविद्याधिकारचिन्ता नास्मदादीनां प्रवृत्तौ उपयुक्ता नापि देवानां तो देवानां ब्रह्मविद्यायाम् अधिकारः वर्तते न वा इति न अस्मदादीनां प्रवृत्तौ उपयुक्तः नापि देवानां ये चिन्ता अस्य किमपि साफल्यं स्यात् तस्य अधिकारः वर्तते न वा वर्तते तो अस्य न तु अस्मदादीनां प्रवृत्तौ अस्माकं देवानां अधिकारे सति अनधिकारे वा सति अस्माकं प्रवृत्तौ तस्य किं प्रयोजनं नापि देवानां यदि अधिकारः नास्ति अधिकारः वा तत्र देवानाम् उपासनादौ प्रवृत्तौ न किमपि उपादेयत अधिकारचिन्तायाः तेषां स्वकीये विग्रहवत्वे तत्प्रयुक्तसामर्थ्यादिमत्वे च सिद्धान्तन्यायनिरपेक्षम् एव अवगतसिद्धान्तत्वात् तो सिद्धान्तन्यायं विना एव तैः अवगति सद्भावात् तेभ्यः उपस्थित वेदार्थत्वात् तेभ्यः सिद्धान्तन्याय अध्ययनानन्तरं तत्र किं भवति प्रमाण प्रमेय संशय प्रयोजन इत्यादिभ्यः
संक्षेप प्रयोजन दृष्टांत सिद्धांतावयव तर्क निर्णय वाद दृष्टांत सिद्धांत अवयव तर्कादि ये एतेषां सिद्धांत न्याय निरपेक्षम येषां विना एव ते जन्मना एव स्वतः प्रतिभात वेदार्था भवन्ति तेषां विग्रहवत्वे तत्प्रयुक्त सामर्थ्यादिमत्वे च तेषां सद्भावः अस्त्येव स्वकीये विग्रहवत्वे तेषां तत्प्रयुक्त सामर्थ्यादिमत्वे स्वकीये विग्रहवत्वे तत्र पुरा अस्मिन् किमासीत् कर्मसु अनधिकारः इति पक्षः शब्द इति चेन्नाथ कर्मणि विरोधः कर्मणि विग्रहवत्वात् एतेषां कर्मसु अनधिकारः इति साधितं किन्तु स्वकीये विग्रहवत्वे तत्प्रयुक्त सामर्थ्यादिमत्वे च सिद्धान्तन्यायनिरपेक्षमेव अवगति सद्भावः तो तत्र देवानां प्रवृत्तिः कथं न भवति देवानां उपास्तौ प्रवृत्तिः कथं नोपयुक्ता यतोहि विग्रहवत्वे तत् प्रयुक्तसामर्थ्यादिमत्वे येषां सिद्धान्तन्यायादि नाम अपेक्षां विना एव येषाम् अवगतिर्भवति तो ब्रह्मविद्यायाम् अधिकारः देवानाम् अस्ति न वा इति चिन्ताया तत्र करटदन्ता काकदन्तपरीक्षा एव तो देवानां माभूत तत्र देवानां अधिकार अनधिकार चिन्तायाः कश्चित् फलं न स्यात् अस्मदादीनां तु स्यात् एव अस्मादीनाम् अधिकार अर्थित्वादि पूर्वकम् एव यत्र उपासनादौ प्रवृत्तिर्भवति तत्र उपासनायाः साफल्यं स्यात् इति स्थितौ होता किं वक्तव्यम् न च देवाः स्वपदानि नित्यानि अनपायिनीति मुक्ति असंभव शङ्कया तत्र न प्रवर्तते देवाः स्वपदानि नित्यानि अनपायिनीति मुक्ति असंभवा शङ्कया तत् देवानां नित्यत्वं देवाः तत्र मुक्तः सन्नपि तत्र देवानां स्वपदानि नित्यानि अनपायिनीति यदि देवपदम इंद्रादिपदम नित्यम और अनपायी तो तरी मोक्षः तो न सिद्ध्यति तो तत्र मोक्षः न भवति और यद्वा मोक्षे सति एव तत्र विरूपाक्षपञ्चाशिकायां प्रोक्तं देवेष्वधिकारमलं व्यपूय शिववद पश्यदात्मानं शिववद यदानीं शिववदात्मानं पश्यति तदानीम् अहम् इन्द्रः देवानाम् अधिपः इति अभिमानं नावशिष्यते तो तत्र नित्य यदि यावत्सु देवाः देवासु स्वपदानि स्वकीयं पदं नित्यम् अनपायि और मोक्ष न सिद्ध्यति इति देवेभ्यः ज्ञायते अतएव तत्र देवानां प्रवृत्तिर्न भवति इति न वक्तव्यं सा च शङ्का तेषाम् इत्थं सम्भाव्यता सा शङ्का कथं भवति देवतासु स्वपदानाम् अनित्यत्वे वैदिकेन्द्रादिशब्दविरोधः प्रसज्येत यदि इन्द्रादिपदानाम् अनित्यत्वं तो तत्र वैदिक इन्द्रादिशब्दविरोधः स्यात् नित्यानि एव स्वपदानि प्रलयेषु तत्तत्स्थानिनो विग्रहाणां च नाशे सति परमेश्वरेण तानि सृष्ट्वा यथा पूर्वं स्वेभ्यः एव दीयन्ते प्रलय व्यवहितत्वात् स्वकीयपूर्वकल्पवृत्तान्तात् स्मृतिः इति अतः तत्र वैदिकादिन्द्रादिशब्देभ्यः पदधारिभ्यः विग्रहवतां तत्र विग्रहवतां प्रलयेषु नाशे सति तत्र इन्द्रादिपदानाम् अपि अनित्यत्वं प्रसज्येत अतः तेषाम् उपासनासु प्रवृत्तौ उपयुक्ता इयं चिंता इति वाच्यम् इति न वाच्यं यत् पूर्वपक्षेण प्रत्याक्षिप्तं तो देवतानां अत्र अस्मिन् प्रवृत्तौ किं प्रयोजनं दत्वा तेषाम् उपासनासु प्रवृत्तौ उपयुक्ता इयं चिंता देवाधिकारः अधिकारानधिकार चिंता देवतानाम् उपासनासु प्रवृत्तौ उपयुक्ता तेषां पूर्वकल्पाधीतवेद तदर्थ स्मृतिमतां सदा पारिजात तरु निकटवर्तिनां च जातिस्वरत्वेन प्राचीन ब्राह्मण जन्मादि अनुष्ठित सत्कर्मा यत्वं स्वपदं
न नित्यम् इति स्वतः एव अवगतिसत्त्वात्। विशुद्धसत्त्वाः देवता जात एव तेषां पूर्वकल्पे वेदार्थ इत्यादीनां यथावत् स्मृतिः वेदार्थ देवानां वर्तते। तत्र कोऽपि अनधीतवेदाः अननुष्ठितकर्माः तस्य कर्मफलं फलत्वात् देवताभावं न प्राप्नोति। तो तत् कथं भवति? स्वर्गे पारिजाततरुनिकटवर्तिनां च यथा पारिजाततरोः सन्निकटे जातिस्परत्वं भवति। अहं पुरा किम् आसीम्, मया किं दृष्टं, किम् अधीतं, किं श्रुतं, किमनुष्ठितं तत्सर्वं पारिजातकल्पस्य सन्निकटे स्थितानां स्वयमेव तस्य स्फुरणा भवति। एवं प्राचीनब्राह्मणजनमादि अनुष्ठितसत्कर्मा यत्नं स्वपदं न नित्यं स्वतः एव अवगति सत्त्वात् स्वतः एव तत्र स्थित्वा अस्मादि इदानीं ब्राह्मण इन्द्रादिभ्यः पारिजात तरोः सन्निकटं गत्वा पुरा अस्मिन् काले अनुष्ठितस्य ब्राह्मणादि योनिमापन्नेन मया यत् सत्कर्म विहितं तस्य कर्मफलत्वेन इदानीम् अहं देवता योनिं प्राप्तः तत्र और तच्च स्वपदं न नित्यं तच्च देवता योनि अभिचिराय तत् देवता पदं मम नित्यं नास्ति इति स्वतः एव अवगति सत्त्वात् स्वयमेव देवताभ्यः ज्ञातुं शक्यते न च अस्मदादीनामेव तच्छोभनं देवतानां दीपेभ्यः सम्पूर्णं ज्ञातम् अतएव उपासनादौ प्रवृत्तिः स्यात् न वा स्यात्। किन्तु अत्र ये देवतानाम् उपासनायाम् अधिकारः वर्तते न वा अस्य चिन्तायाः किं फलम् इत्यत्र मीमांस्यते। न च अस्मदादीनामेव देवोपास्यत्वेन ब्रह्मोपासनसिद्धौ उपयुक्ता। तो अस्मदादीनामेव तद् देवोपास्यत्वेन ब्रह्मोपासनसिद्धौ तस्य अस्य चिन्तायाः अधिकारानधिकारचिन्तायाः उपयोगः अस्मदादीनामेव देवोपास्यत्वेन ब्रह्मोपासनसिद्धौ उपयुक्ता न च देवादीनाम्। उपासना प्रकरणेषु देवोपास्यत्व विशेषणसत्त्वे द्विमूर्धत्वादिवत् आरोपितेनापि तेन रूपेण उपासनोपपत्ति चेद उच्यते। तो ब्रह्मोपासन सिद्धौ ये अस्य चिन्तायाः नाम अस्य उपासनासु अस्य चिन्तायाः इयं चिन्ता अर्थात् अधिकारानधिकारचिन्तायाः अत्र प्रयोजनम् उपयोगः वर्तते इति चेत् उपासनाप्रकरणेषु देवोपास्य अविशेषणत्वेन द्विमूर्धादिवद् आरोपितेनापि तेन रूपेण उपासनोपपत्तेः इति चेत् उपासनाप्रकरणे देवोपास्ति उपास्यत्व विशेषणसत्त्वे द्विमूर्धादिवत् आरोपितेन तत्र द्विमूर्धत्वादि किं द्युभुवादिधिकरणे तत्र आधारात् किं द्युभुवादीनाम् आधारत्वेन धारकत्वेन वा यत् आरोपितेनापि तेन रूपेण उपासना अत्र उपपन्नम् इति चेत् देवता न सन्ति इति व्यवस्थितौ मधुविद्यादीनां तत्तद्देवतापदप्राप्तिफलं न भवेत्। यदि देवोपास्यत्वविशेषणसत्त्वे द्विमूर्धादिवत् आरोपितं देवोपास्यत्वं यदि द्विमूर्धादिवत् तत्र देवतानाम् अपि उपास्यत्वम् आरोपितं स्यात् वास्तविकं न स्यात् तो रूपेण उपासना तेन रूपेण उपासना संभवति देवता न सन्ति इति वस्तु यदि होता एवं अभिप्रयन् देवता न सन्ति इति भवता यत् उच्यते तस्मिन् व्यवस्थितौ मधुविद्यादीनां तत्तद्देवतापदप्राप्तिः फलं न भवेत्। वरुणग्रहनिर्मोकादिवत् वरुणग्रहनिर्मोकः निर्मुक्तः वरुणस्य पाशः यदा यज्ञादौ सर्वादौ ये वरुणपाशः ये वर्णी यत् साधारणतया कथ्यते तत्र वर्णी इति पदवाच्यं वरुणपाशः ये वरुणपाशः ये तत्र मणिबन्धे निबध्यते और यज्ञादौ यज्ञस्य समाप्तौ तस्य
निर्मोकः भवति अर्थात् देवतानां विसर्जनानन्तरं वरुणपाशः निर्मुच्यते वरुणग्रहनिर्मोकादिव बाधितस्य श्रुतत्वेपि विधेयक्रियाफलयोगत्वा फलत्वा योगात् वरुणग्रहनिर्मोकः यद्यपि बाधितस्य श्रुतत्वेपि यद्यपि यावद् वरुणपाशः न मुच्यते तावत् कर्मणः परिसमाप्तिः न भवति किन्तु वरुणपाश वरुणग्रहनिर्मोकः तत् कर्मणः अंगत्वेन न स्वीक्रियते विधेय क्रियाफलत्व अयोगात् बाधितस्य श्रुतत्वेपि फलत्वायोगात् किन्तु अन्यदेव फलं कल्प्यं स्यात् वरुणग्रहनिर्मोकस्य तत्र यस्य कर्माङ्गत्वेन वरुणग्रहनिर्मोकः भवति तत्र अन्यदेव फलं कल्प्यं स्यात् अन्तरादित्य विद्यादिषु आदित्य देवतादि अन्तर्वर्तित्वेन ब्रह्मोपासनं न सिद्ध्येत तो एवं सति अन्यदेव फलं तस्य उपासनायाः प्रसज्येत अन्तरादित्य विद्यासु आदित्य देवतादि अन्तर्वर्तित्वेन ब्रह्मोपासनं न सिद्ध्येत ब्रह्मदृष्टिरुतकर्षात् आदित्यमण्डलावच्छिन्नस्य हिरण्यगर्भस्य ब्रह्मणः तत्र अग्रे वक्ष्यति अन्तिमे फलाध्याये ब्रह्मदृष्टिरुत्कर्षात् ब्रह्मदृष्टि आसीन ब्रह्मदृष्टिरुत्कर्षात् तत्र ब्रह्मदृष्टिः ब्रह्मोपासनं तत्र न सिद्ध्येत यदि अन्यदेव फलं कल्प्यं ज्योतिर्मण्डलादि अन्तर्वर्तित्वेनैव तदुपासनं सिद्ध्येत गति अनुस्मृताओ अचेतनानि अचिरादीनि एव मार्गपर्वत्वेन स्युः आतिवाहिकदेवताया आतिवाहिकदेवताः चिन्तनीयाः न स्युः तर्हि आतिवाहिकदेवतानां चिन्ताया कश्चित् प्रयोजनम् एव न स्यात् ज्योतिर्मण्डलादि अन्तर्वर्तित्वेनैव तस्य उपासना सिद्ध्येत न स्युः भाक्तं च अनात्मवित्वादि इति सूत्रोक्तन्यायेन ज्योतिष्टोमादि कर्मफलं भुञ्जानानां निरन्तर आजानदेव कर्मकर भाव अवगत्य वैराग्यं न सिद्ध्येत ज्योतिष्टोमादि कर्मफलं भुञ्जानानां निरन्तर आजानदेव ये ज्योतिष्टोमादि किं ज्योतिष्टोमेन यदि स्वर्गकामः श्री ज्योतिष्टोमादि कर्मणां फलत्वेन ये आजान देवता रूपेण स्वर्गादौ स्थिताः तेषाम् आजान देव कर्म कर भाव अवगत्याः तेषां कर्मफल भावावगत्या ततः वैराग्यं न सिद्ध्येत न तादृशस्याभिमतस्य सिद्धिः प्रयोजनं देवतांतर सद्भाव प्रसादनस्य मंत्रार्थवादाः प्राप्तिविरोधयोः असतोः प्रदीयमाने अर्धे प्रामाण्यं न जहतीति ये तासां विग्रह साधनोपयोगिन्याय प्रतिपादनस्यापि प्लवाह्येते यदृढात् यज्ञरूप अष्टादशोक्तमवरं येषु कर्म एतच्छ्रेयो ये भिनन्दन्ति मूढा जरां मृत्युं ते पुनरेवापि प्राप्ति विरोधयोः असतोः प्रदीयमाने अर्थे प्रमाणं न जहाति इति एतेषां विग्रह प्रसाधनोपयोगी न्याय प्रतिपादनस्यापि प्लवाह्येते अदृढा यज्ञरूपा अष्टादशोक्तम् अवरं येषु कर्म एतच्छ्रेयो ये विनन्दन्ति मूढा जरा मृत्युं ते पुनरेवापि यन्ति अनेन अदृढ़ेन यज्ञरूपेण अष्टादशोक्तम् अवरं येषु कर्म अवरं कर्म नाम ये देवांतर सद्भाव प्रापकं ज्योतिष्टोमादिकं यत् भवति तेन एतच्छ्रेयो विनन्दन्ति मूढा जरा मृत्युं ते पुनरेवापि अपियन्ति ये एतदैकपरिमिताः यज्ञेनैव स्वर्गलोकप्राप्तिरेव एव अन्यतमः यज्ञादिरेव धर्मः यज्ञफलम् एव मोक्षः इत्यादि मनवानाः ते ये एतत् श्रेयो ये अभिनन्दन्ति एतदेव यज्ञफलम् एव श्रेयः ये
मूढ़ाः अभिनन्दन्ति ते जरामृत्युं ते पुनरेवापीयन्ति। जरामृत्युं नाम तेषां जन्ममृत्युप्रसङ्गः न कलानीमपि क्षीयते। जायस्व म्रियस्व इत्यत्र एतत् तृतीयं स्थानं तेनासौ लोको न सम्पूर्यते तस्मात् जुगुप्सेत इत्यादि मन्त्रार्थवादैः विवेकवैराग्यत्वं सिद्ध्यति प्रदर्शनम् अपि प्रयोजनम् इत्यादि तुह्यं तो एवं देवताधिकरणे देवानाम् अधिकारः निरूप्य तत्र अन्येषां देवानाम् अधिकारत्वेन कर्मसु अधिकृतानां ब्राह्मणादिजन्मेषु अनुष्ठितेन कर्मणा तेषाम् अजानदेवताभावप्राप्तिः ततः निर्वेदे सति एव तत्र ब्रह्मावगतिः यद्वा स्वात्मा भेदेन अभ्युपगमः विवेकवैराग्यपुरस्सरं स्वात्मा भेदेन अभ्युपगमः अपि सिद्ध्यति। तो तत्र यद्यपि देवतानाम् अत्र अधिकारः एव तथापि तत्र विवेकवैराग्यादीनां तत्र माहात्म्यम् अतिशेरते। शिवम मणिजी संप्राप्तः। तो देवताधिकरणे कति सन्ति पंच सप्त सूत्राणि सन्ति। तदुपरि अपि बादरायणः संभवात् विरोधः कर्मणीति चेत् नानेक प्रतिपत्तेर्दर्शनात् शब्द इति चेत् नातः प्रभवात् प्रत्यक्षानुमानाभ्याम् अत एव च नित्यत्वं समान नामरूपत्वाच्च आवृत्तौ वक्ति विरोधो दर्शनात् स्मृतेश्च मधुवादिषु असंभवादनधिकारं जैमिनेः ज्योतिषी भावात् च भावन्तु बादरायणो अस्ति हि। अस्य संक्षेपः अत्र लिखितम्। देवानां नास्ति ब्रह्मादि कृतिर् अधिगताः ते हि सामर्थ्यहीनाः तत्सत्त्वैः पदैक्यात् समधिगतफलानार्थिनो नापि वैद्या तेषां या ब्रह्मविद्या स्वधिकृतिघटना यद्यपि स्यान्न सा स्यात् वस्वादीनां वसुत्वादीनां वसुत्वादिगति फलकस्यात्मयो आत्मयोपासनासु मंत्रार्थवाद प्रकटित नवदशां भवाद सर्गतो अन्यत ग्रामंत भुवनमधिगताः ते स्वयं भातविद्याः तत्तेषां ब्रह्मविद्या श्रुतिकृतिरचला भाविवस्वादि ताप्त्यैः वसुवादिता आपद्यैः वसुवादीनामपि स्वान्तर् गिरिशमताओ अंत गिरि गिरि गिरिशमताओ अंततो भावि मुक्त्यै वेतावता ये मुक्तिनिकरणं जातं देवताधिकरणं समाप्तम्। सूत्रार्थचंद्रिकायां देवताधिकरणम् केचित् मतान्तराणि अपि अवलोक्यन्ते। भगवत्पादमते पूर्वं मनुष्याधिकारं शास्त्रम् इत्युक्ते तर्हि अमनुष्याणां देवतानाम् अधिकारो न स्यादित्याक्षेप्य समाधीयत इति आक्षेप संगत्या प्रसंगसंगत्या वा इदम् आरभ्यते। तदुपरि बादरायणः संभवात् अस्य तद यो देवानां प्रत्यबुध्यत स एव तदभवत् इत्यादि बृहदारण्यक वाक्यविषयः। अत्र किं देवतानां ब्रह्मविद्यानाम् अधिकारोऽस्ति उत न वा इति सन्देहः। देवानां विग्रहवत्वे प्रमाणाभावात् तेषाम् अर्थित्व सामर्थ्ययोः असम्भवात् च नास्ति ब्रह्मविद्यायाम् अधिकारः इति पूर्वपक्षः। सिद्धान्तस्तु तदुपरि अपि तेषां मनुष्याणाम् उपरिष्टात् देवादयः तेषामपि अस्त्येवाधिकारः सम्भवात् अर्थित्वसामर्थ्यादि अधिकरण संभवात् अर्थित्व सामर्थ्य वैदुष्य और शास्त्र पर्युदासत्वादि हेतुभ्यः अधिकारस्य संभवात् ब्रह्म विद्यायाम् अधिकारो अस्ति इति बादरायणाचार्यो मन्यते। तो एतावता ये भगवत्पादमतम्। तदनन्तरं अग्रे अपशूद्रादि अधिकरणं भविष्यति श्वः।
तो मनुष्य देवतानाम् अधिकारः सिद्ध्यति तत्र उच्चावचानाम् उपरि उपरि तत्र इति वचनात् मनुष्येभ्यः उत्कृष्टतराणां देवतानाम् अर्थात् गन्धर्वादीनामपि अधिकारः वर्तते। एक पतंजलि नाम्ना गन्धर्वेण काचित् महिला काचित् बालिका ग्रस्ता तस्याः द्वारेण एकेन ब्राह्मणेन किं तस्य उपासना पद्धतिः अधिगता अर्थात् गन्धर्वादीनामपि तत्र अधिकारः ऋषीणामप्यधिकारः। तो एवं एतेषाम् अधिकारम् अनुद्य और अनधिकारहेतून् निराकृत्य इदानीं मनुष्येषु कस्य अधिकारः कस्य न इति मनुष्येषु अपि तर्हि त्रैवर्णिकानां सर्वेषामेव तत्र अधिकारः स्यात्। तत् तस्य मीमांसा क्रियते अपशूदात्याधिकरणे शुगस्तदनादरश्रवणात् शुगस्तदनादरश्रवणात् तस्य नामैव अपशूद्राद्यधिकरणं वर्तते। विधुरादीनाम् अधिकारः अनाश्रमिणाम् अधिकारः नास्ति। अनाश्रमिणः उत्सृष्टाः विधुरादीनाम् अधिकारः वर्तते किन्तु कुर्यात् किञ्चित् न वा कुर्यात् मैत्रो ब्राह्मणमुच्यते इति स्मार्तवदनम् उदाहृत्य ब्राह्मणानां विधुराणाम् अनाश्रमिणाम् अधिकारः वर्तते शूद्रस्य अधिकारः नास्ति संस्कारपरामर्शात् तदभावाभिलापात् च तत्र संस्काराणाम् अभावात् तत्र एतेषां विद्यायां ब्रह्मविद्यायाम् उपासनायाम् अधिकारः नास्ति। हाजी बॉबी भट्टी जी प्रणम्यन्ते स्वामी चरण अस्मिन् पद्मे स्थितां पदवर्णां दामिहो पको ये श्रियम् एता श्रीसूक्ते वर्तते ऋचा मायाशक्त्या संकोचितः पुरुषः शुद्धविद्यया एव पुनर्मुक्तिं वेश्यति इति तथ्यम्। मायाशक्त्या संकुचितः पुरुषः शुद्धविद्यया पुनर्मुक्तिं वेश्यति। मायाशक्तिः भवति अत्र पुरुष इति नाम पतिरेव पशुभावं स्वात्मा स्वभावं प्रच्छादनाय पशुभावं प्राप्य कंचुकादिभ्यः परिचिन्नः सन् पशुत्वं प्राप्नोति। किन्तु आत्मनः शिवत्वं न विस्मारयति। तो मायाशक्त्या संकोचितः पुरुषः अर्थात् कंचुकितः सन् शुद्धविद्याया एव शुद्धविद्या मायायाः उपरितना शुद्धविद्या भवति तया एव पुनर्मुक्तिं वेश्यति इति तथ्यं दृष्टान्तपुरस्सरं प्रस्तौति। तत्र पदमरुचिवेद्यमण्डले तत्र पद्मरुचिवेद्यमण्डले स्वादुनि प्रकटमे युवान्लयम् स्वादुनी प्रकटमेयवान्लयम् माययां पुरुषो निमीलितः माययाम्ब पुरुषो निमीलितः त्वद्धियोन्मिषति विद्यया वृतः। तद्धियोन्मिषति विद्ययावृतः। अस्य पदसंगतिः स्यात् तत्र पद्मरुचिवेद्यमण्डले वेद्यमण्डले पद्मनिभं पद्मसदृशं यत् वेद्यमण्डलम् स्वादुनि प्रकटिमेयिवान्लयम् तत्र वेद्यमण्डलम् अर्थात् पद्मे पद्मस्य वेद्यमण्डलं भवति वेद्य अतिरिक्त दशा भवति शुद्धविद्यायाः अधस्तने माया प्रमातुः भवति अतिरिक्त वेद्य और अतिरिक्त वेद्य दशाया। तो तस्मिन् प्रकटमेय्यमान्लयो तस्मिन् स्वादुनि अर्थात् तस्मिन् स्वादुतरे अर्थात वेदक अर्थात चिति अतिरिक्त दशाया अंतर्मुखतया विद्या अंतः परिस्पंद रूपेण यत्र शुद्ध विद्यायां भवति लयः भवति माययां पुरुषो निमीलितः स पुरुषः मायया मायाशक्त्या स्वभावं विस्मार्य निमीलितः। पद्मरुचि वेद्यमण्डले स्वादुनि प्रकटिमेयिमान् स्वादुनि नाम तत्र विषय
भोक्ता एव भोग्यरूपेण सदा सर्वत्र अवस्थितः इति कृत्वा भोग्य भोग्य आत्मनः भोक्तारूपं विस्मार्य केवलं भोग्य मात्रे पर्यवसितः वेद्यमात्रे वेद्यमण्डले बहिर्मुखतया प्रसृतः सन् स मायया पुरुषः निमीलितः स्वभावः यस्य निमीलितस्वभावः सन् त्वद्धिया शुद्धविद्यायाः उदये सति उन्मिषति विद्यया वृतः उन्मेषः भवति उन्मेषः स तु विज्ञेयः स्वयं तम उपलक्षयेत् त्वद्धिया अर्थात तवदत्तधिया एवमपि अर्थः शक्यते अनुग्राहिकात्मिकया शक्त्या निपतितया विद्यया आवृतः शुद्धविद्यया आवृतः तत्र अंतर्मुखतया सः स तु उन्विशति अर्थात निमीलनं भवति ये अत्र मायाधस्तनेषु मा शून्य प्रमाता माया प्रमाता वस्तुतः निमीलित दृष्टिर्भवति स स्वभाव व्यतिरिक्तं सर्वं पश्यति स्वभावश्च तत्र आच्छाद्यते किन्तु अंतर्मुखतया शुद्ध विद्यायाः उपरितनासु अवस्थासु अंतः परिस्पन्दरूपेण यत् प्राप्नोति तद्भवति उन्मेषः विद्ययावृतः उन्मिषति स्वशिव सद्भावे शक्तिरूपेण स्वात्मानम् उन्मिषति तस्य शक्तेः इदन्तायाः तनुगतायाः अहन्तायाः उन्मेषः भवति। जी स्वामी चरण। तो कथं भूते जगत् पद्मरुचिः पद्मस्य रुचिः तस्य तद्वद् यद्वेद्यमण्डलं प्रमेयजातं पद्मरुचिः तत्र प्रमेयजातं वेद्यमण्डले सन्निधे कर्णिकायां यदि भवति अहन्तायाः स्फारः इदन्तायाः स्फारः पत्रादिषु भवति तो एवं स्वादुनि विषयानन्दपूर्णे पुरुषो अणुर्जीवः प्रकटं लयमासिक्तं ये इवान् प्राप्तवान् यतो असो मायया तिरोधानकर्या मायाशक्त्या निमीलितः सर्वकृतृत्वादिभिर्वञ्चयित्वा संकोचं प्रापितः पुनर्विद्यया शुद्धविद्यया वृतो यतस्तु त्वद्धिया तत्समावेशेन उन्मिषति त्वद्धिया अर्थात् तव दत्तधिया स्वदत्तं स्वदीयं स्वार्थं स्वस्मिन् यस्यति मां स्वयं त्वद्धिया स्वरूपालोकेन स तु विकसति पदमे ब्रह्मण आविर्भावात् पदमस्य अत्र एकः अर्थान्तर ऊहे पदमरुचि वेद्यमण्डले पदमरुचि अर्थात् परमेश्वरः ये किं सरसिज भवः ब्रह्मणः और पदमस्य विष्णोः लक्ष्म्योरायुधत्वात् पदम एव जगदारम्भकत्वम् इत्यभियुक्तं तत्र एवात्र प्रमेयस्य पदमरुचित्वं साभिप्रायं वर्णितं प्रमेयस्य स्वादुत्वम् अपि प्रमेये सति प्रमाण प्रमेये रस्यत्वं भवति शास्त्रसमर्थितं नैव रज्ज्वां नास्ति भुजङ्गस्त्रासं कुरुते च मृत्युपर्यन्तं भ्रान्तेर्महती शक्तिर्न विवेक्तुं शक्यते नाम ये मात्यायः अपूर्णत्वं प्राप्तः माययां पुरुषो निमीलितः ये मायायाः ईदृशं महत् वैचित्र्यं मायायाः एव बहु शक्तिर्वर्तते यत् यद्यपि रज्ज्वां भुजङ्गमः नास्ति तथापि तत्र अवस्रोहुदः विभुजङ्गमः रज्ज्वां विष्ट्य भयवैवर्णपलायन स्वेदकम्पादि भयलक्षणानि उत्पादयति मृत्युपर्यन्तं भ्रान्तेर्महती शक्तिर्न विवेक्तुं शक्यते नाम इति मायायाः पूर्णत्वाख्यातिरूपायाः पूर्णत्वस्य आख्यादिरूपं पूर्णत्वस्य आत्मनः पूर्णस्वभावस्य व्यवच्छेदकत्वं भवति मायायाः तो तस्याः मायायाः अतादरूप्यप्रतिभासने वृहती शक्तिः तत्र किं भवति अतस्मिंस्तद्बुद्धि जनयित्री अतस्मिंस्तद्बुद्धि आपादिका माया भवति तो तत्र बृहती शक्तिः न केनापि विचारयितुं पार्यते तो स्वयं विचारेण
तस्य न भवति यतो हि विचार विचार सामग्र्याः मनबुद्धि अहंकार इत्यादीनाम् एव तत्र मायान्तरवर्तित्वात् तत्र केनापि केवलं तत्र विचारमात्रेणैव तन्न न सिद्ध्यति। यथा रज्जौ सर्पोऽयम् इति सर्प अध्यवसायो वसन्नपि भयम् आमरणं विदधाति भूतमियं ब्राह्मणी इति कल्पितः प्रवादः। भूतमियं ब्राह्मणी इति कल्पितः प्रवादः प्राणिनः सचेतनान् भीषयति। काचित् ब्राह्मणी मृदा पश्चात् सा ब्राह्मणी अमृता एव कैचित् एवं प्रवादः परिवादः प्रसारितं यत् ब्राह्मणी मृदा। तो सा ब्राह्मणी न क्वापि मृदाः, सा तथा यथावद् वर्तते, किन्तु तस्यां दर्शनेन सर्वो जन भीतात्रस्ताः परायिता। यदि ब्राह्मणी तु मृदा आसीत्, तदानीं काचित् ये भूतरूपिणी काचित् प्रेतरूपेण विहरति, जनान् भीषयति, भोक्तुम् अनुसरति। तो स्थाणु भूतमत्वा मार्गं परित्यज्य गन्तारो न केनापि सचेतनेन प्रबोधितानि वर्तन्ते। तो तत्र स्थाणु भूतं मत्वा भूतं इयं ब्राह्मणी, तत्र काचित् ब्राह्मणी मृदा स्थाणुं वीक्ष्य औ सा एव ब्राह्मणी भूतः प्रेतात्मा रूपेण पुरोवर्ति मां भोक्ष्यति इति भीतः त्रस्तः स तु पलायति। और केनापि तत्र विचारः वराकः किं करिष्यति। एवं अन्यद् बहु काल कल्पना मात्र सारं बिभ्रतं विभ्रम विजृंभितं भ्रान्त्या देहादि आत्मतया अभिमन्यते, यया निरन्तरं स्वर्ग नरक जन्म मरण प्रबन्धभाजाः पशवः। तत्सर्वं भवति अनात्मज्ञानाम् एव विभीषिका, बालानां विभीषिका भवति। न पुनः परव तत्र विचारेण तन्नावगच्छते। भगवत्याः स्वदत्तधिया अर्थात भगवत्याः भगवती रूपेण गुरुः भवति साक्षात् शक्तिरूपः, श्रीगुरुः परमकारणभूता शक्तिः। तेन यदानीं शक्तिपातादिविधौ और पाशच्छेदनादिविधोः मलापकरणादिविधौ यदानीं शिष्यः प्रबुध्यते, तदानीम् एव एतेषाम् अवस्तुभूतानां ये मायाधस्तनीयानां शून्यप्रमातुः असत्प्रमा निराकरणं भवति। न पुनः परमार्थतः स्वात्मनो धर्मादिकं किञ्चित् विद्यते, तस्य निरवच्छिन्न चिदानन्दैः घनत्वात्। विद्यया वृत्ति इति पाठे विद्यापदेन अशुद्ध विद्या ग्राह्या। वृतोणो ये अशुद्ध विद्या कंचुकपंचकेषु भवति अविद्या, तत्र माया विद्या राग काल कला अविद्या नियतिः अविद्या पुरुषः प्रकृतिः इति तत्र अशुद्ध विद्या एव विद्या इति पदेन अविद्या इति केचित्सु अविद्या इत्यपि स्वीक्रियते। तया वृतो अणुः प्रकाशाभिन्नविमर्शरूपया त्वया एव विकासम् आप्नुयात् नान्यथा इति स्वतः सपौरुषेण दिङ्व्यामोहः यदि केनचित् प्रक्रियया यदि दिङ्व्यामोहं निवारयेत् तो तत्तु निवारिते दिङ्व्यामोहे तस्यैवं विधः प्रमा जायते। तावन्तमां कालं मोहे नैव विडम्बितः। यदानीं विडम्बितः यदानीं व्यामुग्धः तदानीं तस्य किमपि श्रवणं मननं योग प्राणायाम इत्यादि तद्व्यामोहस्तु नैवापगमिष्यति। अथ इदानीं यथा देहोऽयं संविदपीठरूपः तथैव विश्वमिदं चिन्मयपीठरूपम् इति तथ्यम्। तो यदि शरीरं परमाकृतिः शरीरं यथा पीठ संविदपीठरूपं, तत्र पुनः वर्तते एकः एवं षट्त्रिंशत्तत्त्वात्मिके स्वशरीरे महायोगपीठे निजेष्टदेवतां चिन्तयेत्। महायोगपीठात्मकं शरीरदेहोऽयं संविदपीठरूपः तथैव विश्वमिदं चिन्मयरूपपीठम् इति। यथा शरीरं तथैव विश्वम् अपि चिन्मयरूपं षट्त्रिंशत्तत्त्वात्मकं चिन्मयपीठं तत्तथ्यं तंत्रागम संप्रदाय समर्थितं लोकोपकाराय विवृण्वन्। यद्यपि तत्र ये सर्वेभ्यः जनेभ्यः भवतां काव्यरूपेण तत्कथम् उद्घाट्यते, उद्घाटनं मातुः
उद्घाटनं स्यादुरोजयोः इति तन्त्रे लिखितं परशुराम कल्पसूत्रे को प्राकट्यात् निरयः तन्त्रागमरहस्यं यस्मै कस्मैचित् दीक्षित व्यतिरिक्ताय न उद्घाट्यते येषां कृते न प्रदीयते न उद्घाट्यते अथ इदानीं लोकोपकाराय तन्त्रागम संप्रदाय समर्थितम् एवं तथ्यं लोकोपकाराय यतो हि जनाः एनं मदम् आसाद्य प्रफुल्ल कमलवर्णनं वर्णननिमेषण व्याहर तो तदैव यत्पुरा कमलम् इति कमलं नाम किमासीत् पदमरुचि वैद्यमण्डले वैद्यमण्डलरूपकमलं यत्र प्राक्तने श्लोके यत् प्रतिपादितं यद् निरूपितं तत्तदर्थदलशोभितं इदानीं प्रफुल्लकमलनिमेषेण अर्थात् प्रमात्र प्रमाण प्रमेय जातं स्वस्मिन् कबलीकृतं स्वस्मिन् कबलीकृतं येन कमलेन तादृशं कमलं उपवर्णयन् भगवतीं स्तौति तत्तदर्धदलशोभितं जहन् तदर्थल शोभितं जवन् चलो कोई बात नित्यनिर्लसितमम्बवारिजं निद्रमुल्लसितमम्बवारिजं त्वद्विमर्शमकरन्दनिर्भरं त्वद्विमर्शमकरन्दनिर्भरं पीठतां व्रजदित यत्र चिन्मयम् पीठतां व्रजति यत्र चिन्मयम् यत्र चिन्मयं पीठतां व्रजति कीदृशं चिन्मयं त्वद्विमर्शमकरन्दनिर्भरं त्वद्विमर्शमकरन्द अर्थात् अमृतेन संभृतं तादृशं तत्तदर्थदलशोभितं तत्र अर्थरूप दलेभ्यः शोभायमानं यत्र तं परित्यज्य निद्रम् उल्लसितमम्बवारिजं यत्र निद्रं जहन् अर्थात् मुगुलीभूतं यदानीं सूर्यादिरश्मिभिः निद्रां जहत् परित्यज्य यत्र वारिजम् अर्थात् बोधकमलं समुन्मीलत संवित कमलमकरन्दैकरसिकं भजेऽहं सत्त्वन्दं किमपि महतां मानसचरं यदालापादष्टादशगुणितविद्यापरिणति तदा धत्ते दोषाद्गुणमखिलमत्र पयैव तत्र विमर्शमकरन्दनिर्भरं वारिजं चिन्मयं वारिजं पीठतां व्रजति निद्रां उल्लसितं वारिजं तत्तद अर्थदलशोभितम् अर्थदल अर्थात् अकारादि क्षकारान्त मातृकावर्णानि मातृकाक्षराणि पृथिव्यादि शिवादि पृथिव्यन्तानां अन्तेभ्यः दलेभ्यः शोभितं यत् संवित् कमलं वर्तते तत्र पीठतां व्रजति तत्र चिन्मयं तत्र भवत्याः तत्कमल सतु कमलपुष्पं पीठतां व्रजति तव निवासाय पीठरूपं भवति तत्र पीठतां व्रजति यत्र विश्वार्थकं सम्पूर्ण यत्र पीठः कामपूर्णजकार तत्र कमलदलं परिकल्प्यताम् अष्ट तत्र षट्त्रिंशद्दलात्मकं तस्य कर्णिकायां रेखात्रयं सत्वरजतम इति रेखात्रयं भवति तस्य अभ्यन्तरे त्रिकोणं भवति तत्र कामपूर्णकापूजाओ इति कामगे पूर्णगिरि औव्याणपीठः तस्य मध्ये भवति किं नाम कर्णिकाया मध्ये बिन्दुः भवति तस्मिन् बिन्दौ भगवती विराजमाना भगवत्याः पाठः तत्र भगवत्याः निवासः भवति कमलदलैरुत्पुल्लं पीठत्वेन रूपयित्वा भोग मोक्ष उभयपुरुषार्थसाधकतया तस्य मातृशरणगतानां भोगमोक्षयोः करदलगतत्वं साभिप्रायं संसूचितम् तस्य विस्तरः व्याख्यानमस्य व्याख्यानं स्वविचारयिष्यामः ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्मा परमार्थावभासिने नम्यन्ते
श्री गुरु नारायण स्वामीजी नारायण